శ్రీ గణేశాయ నమః. శ్రీ గురుభ్యో నమః. శ్రీ సరస్వత్యై నమః. సంస్కృత సంభాషణం. శాకాపణః. आपणिकः. आगच्छतु भगिनी, किम् आवश्यकं? मम समीपे अलाबूः, उर्वारुकं, कर्कटी, कूष्माण्डं, भस्मकूष्माण्डं, कोशातकी, घृतकोशातकी, कदलीशलाटुः, आम्रशलाटुः, तिन्त्रिणीशलाटुः, कारवेल्लः, पटोलः, बिम्बिका, भिण्डिः, वार्ताकः, रक्तवृन्ताकः, शिग्रुः, कदलीकुसुमं, पलाण्डुनालाः, कपित्थं, हरितकं, पुष्पकेमुकं, तिन्त्रिणीपल्लवाः, जीवन्ती, वास्तूकं, शाकवीरः, उपोदकी, मेथिकापत्राणि, निष्पावः, निष्पावकः, गोराणि, वर्तुलकम्, आलुकं, श्यामालुकं, मधुरालुकं, सूरणः, पालङ्गः, गृञ्जनकं, मूलकं, काष्ठमूलकं, लवणः, रक्तमरीचचूर्णं, तिन्त्रिणी, हरितमरीचिका, पक्वमरीचिका, शुष्कमरीचिका, शुष्काम्रं, कृष्णनिम्बं, कुस्तुम्बरी, पूतनी, छत्राकं, कुक्कुटाण्डं, महामरीचिका, कारवेल्लकः, शिखामूलं, डिण्डिसः, दमनिका अपि सन्ति. निस्त्वचकम् अपि अस्ति मम समीपे. एतत् निस्त्वचकम् अपि मम समीपे एव लभ्यमस्ति. पश्यतु, किं किम् आवश्यकम् इति वदतु, अहं ददामि. महिला: अस्तु महोदय, बहुशाखानि सन्ति खलु? बहुशाखानि सन्ति खलु? अहं पश्यामि. एतस्य कूष्माण्डस्य 1 किलो परिमितस्य कति रूप्यकाणि? तस्य किलो परिमितस्य 8 रूप्यकाणि भगिनी. अस्तु, अर्ध किलो परिमितम् आलुकं ददातु. कूष्माण्डः मास्तु वा? वदामि, किलोद्वयमितं कूष्माण्डं, 1 किलो परिमितं गुञ्जनकम्, अर्ध किलो महामरीचिकां च ददातु. वृन्ताकम् अपि 1 किलो परिमितं ददातु. एतानि विण्डीनिकानि नष्टानि खलु? उत्तमानि न आनीतवान् किम्? उत्तमानि विण्डीनकानि स्यूते एव सन्ति. आवश्यकं किम्? किलो परिमितं ददातु. आहत्य कति रूप्यकाणि इति वदतु. शीघ्रं गन्तव्यम्. आहत्य 75 रूप्यकाणि भगिनी. कारवेल्लं मास्तु वा? तिक्तम् इत्यतः मम गृहे न खादन्ति भोः. पर्याप्तम्. अस्मिन् स्यूते सर्वाणि स्थापयतु. धनं स्वीकरोतु. आपणिकः: परिवर्तः नास्ति किम्?